सेवितं कवितंतो फलचारुवक्षणं पातुतं शोकविनाशककारकं नमामि विघ्नेश्वरपादपङ्कजं सवैले फूलसे तालिएर गणेशजीको वन्दना गरौँ। ओम नमस्ते गणपतये तमेव केवलं कर्तासि तमेव केवलं कर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् महात्मासि नित्यं ऋतं अस्मि सत्यं अस्मि अवतं मम ओंकारं मम सर्वतारं मम धातारं वाणिज्यं प्रस्ताता प्रस्ताता उत्तराता वदज्ञाता वधराता सर्वतो मां पाहि समन्ता त्वमन्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं सच्चिदानन्दाद्वैतयोचितं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तमतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नभो निभो नभः त्वं चत्वारि वाक्यभूतानि त्वं गुणात्रयितः त्वं कालत्रयितः त्वं देहात्रयितः त्वं मूलाधारस्तोऽसि नित्यं त्वं शक्तितात्मकः त्वमेकिनो ध्येति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा भूर्भुवः स्वगणादि ब्रह्मचार्य गुणादि तदन्तमनुसार रूपमकार पूर्वरूपमकार मध्यरूपमनुसारस्य बिन्दुरुत्तरूपं नारद सत्यं सविता सन्ति सैसागर सविद्यागण करेचे निश्चित गायति संतः गणपति देवता ओम गणपतये नमः एकदन्ताय धनियो क्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणे रक्तं च प्रथमत्तै विभ्राणां मूषकत्तजं रक्तं लम्बोदरं सुवर्णकं रक्तवासं रक्तपूजितं भक्तानुकम्पितं देवजगत्कारणमुच्यते अभिभूतं च जिज्ञातो भृग्नेत्सातमेवं ध्यायति नित्यं च योगी योगिनः नमो भ्रातपतये नमो गणपतये नमः गणपतये नमः ते अस्तु नमो धराय विघ्नविनाशिने श्रीसुताय श्रीवरदप्रतये नमः हरिः ओम महागणानां हवामहे प्रियानां हवामहे निधिनां हवामहे पशोपमाहवजानि गर्भमा तवजासि वरधम्मं गुरुगणाधिपतये नमः स्मराते गन्धाक्षं पुष्पं च समर्पयामि सहस्रमूर्तये सहस्रपादाय चित्रोर्वाहवे सहस्रनाम्ने पुरुषाय सहस्रते सहस्रकोटिवधारिणे नमः शुभं भवतु कल्याणं आरोग्यं सुखसम्पदा आत्मज्योति प्रकाशाय दीपज्योतिर्नमस्तुते ओम कर्मचाक्रे दीपनारायणाय नमः सर्वोपचाराते गन्धाक्षं पुष्पं समर्पयामि कर्मचाक्रे दीपनारायणाय नमः शुभं भवतु कल्याणं आरोग्यं सुखसम्पदा आत्मज्योति प्रकाशाय दीपज्योतिर्नमस्तुते ध्याये नित्यं मये संरचितगिरिनिभं चारुचन्द्रावतं संरत्नकल्पोजनङ्गं वरसमृगवरां वेदिहस्तप्रसन्नं पदमासीनं समन्तास्तुतमवरगणैर्व्याघ्रकृतिं वसानां विश्वाभं विश्वभङ्गं निखिलभयहरं पञ्चवस्त्रं त्रिनेत्रम् ओम श्री भगवते नर्मदेश्वर शान्त सदाशिवाय नमः ध्यानार्थे बिल्वमन्त्रं समर्पयामि हरिः ओम महासुतवा महासर्वसुतवालो मणिमालतासिनः श्वेतः श्वेताख्यरुदते रुद्राय कर्णैव वरदाज्ञानाद्वैतान्मो रूपाः पार्जन्याः श्री भगवते शान्त सदाशिवाय नमः नर्मदेश्वर शान्त सदाशिवस्य शिव श्री महामृत्युंजय रुद्राय नमः स्नानीयं जलं समर्पयामि ओम श्री भगवते नर्मदेश्वर शान्त सदाशिवाय नमः स्नानं समर्पयामि स्नानान्ते शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि श्री भगवते महारुद्राय नमः तदि स्नानम् तदेकाभोकारिकं कठोरसुजवासिनः सुरविनोमुखाग्रगमनायुङ्कितारिकात्तः ओम श्री भगवते शान्त सदाशिवाय नमः महामृत्युंजय रुद्राय नमः श्री नर्मदेश्वर शान्त सदाशिवाय नमः तदि स्नानं समर्पयामि तदि स्नानान्ते शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि भवाय नमः शंकराय मस्कराय नमः शिवाय शिवतराय नमः घृतं निमिषे घृतमस्य जोनिघृते सृतो घृतमस्य धाम अनुपद
शुद्धोदके स्नानं समर्पयामि शुद्धोदके स्नानान्ते आचमनीयं जलं समर्पयामि मधुस्नानम् गायते मधुसरन्ति सिद्धः मातरिणः सन्तमुदो मधुमादिवतो व्रतः मधुदेवरतुनः मधुमानतसूर्यः माधुर्यगामो भवन्तु नः ॐ श्रीभगवते श्याम सदाशिवाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदके स्नानं समर्पयामि शुद्धोदके स्नानान्ते आचमनीयं जलं समर्पयामि श्रीभगवते शान्त सदाशिवाय नमः समाहितं माता सूर्य समाहितं महानमः भवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः श्रीभगवते सर्वसदा शिवाय नमः शर्कराय स्नानं समर्पयामि शर्कराय स्नानान्ते शुद्धोदके स्नानं समर्पयामि शुद्धोदके स्नानान्ते आचमनीयं जलं समर्पयामि आचमे मृगाचमे खलुअंगराचमे श्यामाकाचमे नीवाराचमे नोदोमाचमे मसूराचमे चित्रेण कल्पन्तां श्रीभगवते शान्त सदाशिवाय नमः अक्षताच्यन्नमे वदन्तैवं यादो गतशुभानवो विभ्राम विषया भते चोदान्मिन्द्रते हरे श्रीभगवते शान्त सदाशिवाय नमः अक्षतं समर्पयामि नित्यं भस्मं गिजं मनोगमनिनो विसर्जनं